मूर्तिरहस्यं ऋषिर्वाच नन्दा भगवतीना नामया भविष्यति नन्दजा स्तुता सा पूजिता भक्त्या वशीकुर्याज्जगत्त्रयं कनकोत्तमकान्ति सुकान्ति कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघा तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहम् रक्ताबरा रक्तवर्णा रक्तर्वाभूषणा रक्तायु रक्तनेक्तेश रक्तक्षणन खा रक्तदशना रक्तंति का पति नारीवाता देवी भजे जनम वसुधे विशाला साुगलस्तनी लंबावती स्थूलौतावती वमनोहरौ कर्कशावती काौत भक्तान संपाद ये देवी सर्व का मधुखौ स्थनौ खड्गम पातंच च बिभर्ति आख्याता रक्त चामुंडा देवी योगेश्वरी ति च अनया व्याप्तम जगस्थ वरजंगमम इमाम यह पूजे ये भक्त्या सव्याप्नोति चराचरम अधीते ये इमाम नित्यम रक्त दंत्या वपुस्तवम देवी पतिम प्रियमिवांगना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रिवली विभूषिततनूदरी सुकर्कषसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिं शिलीमुखा पूर्णं कमलं कमलालया पुष्पपल्लवमूलादिफलाढ्यं शाकसंचयं काम्यानन्तरसैर्युक्तं कार्मुकं च स्फुरत् कान्तिबिभ्रती परमेश्वरी शाकम्भरीशताक्षी सा सैव दुर्गा प्रकीर्तिता विशोका दुष्टदमनीशमनी दुरितापदाम् उमा गौरी सती चण्डी कालिका सा च पार्वती शाकम्भरीं स्तुवन् ध्यायन् जपन्सम् पूजयन् नमन् अक्षय्यमश्रुते शीघ्रमन्नपानामृतं फलं भीमापि नीलवर्णा सा दंष्टा दशनभासुरा विशाललोचना नारी वृत्तपीनपयोधरा चन्द्रहासं च डमरुं शिरःपात्रं च बिभ्रती एकवीराकालरात्र्यस्यैवोक्ता कामदास्तुत तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरसङ्काशा महामारीति गीयते इत्येता मूर्तयो देव्यायाख्याता वसुधाधिप जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित्त्वया व्याख्यानं दिव्यमूर्तीनामभीष्टफलदायकं तस्मात् सर्वप्रयत्नेन देवीं जपनिरन्तरं सप्तजन्मार्जितैर्घोरैर्ब्रह्म समैरपि पाठमात्रेण मन्त्राणाम् उच्यते सर्वकिल्बिषैः देव्याध्यानं मयाख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वं प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरी इति मूर्तिरहस्यं सम्पूर्णम्